रुचिरा प्रथमो भागः षष्ठ वर्गाय संस्कृत पाठ्यपुस्तकम् प्रवाचकः पाठकोपनाम राजीव नयनः द्वादशः पाठः दशमः त्वम् असि। एकदा दश बालकाः स्नानाय नदीम् अगच्छन्। ते नदीजले चिरं स्नानम् अकुर्वन्। ततः ते तीर्त्वा पारं गताः। तदा तेषां नायकः अपृच्छत्, अपि सर्वे बालकाः नदीम् उत्तीर्णाः? तदा कश्चित् बालकः अगणयत्, एकः, द्वौ, त्रयः, चत्वारः, पञ्च, षट्, सप्त, अष्टौ, नव इति। सः स्वं न अगणयत्, अतः सः अवदत्, नव एव सन्ति, दशमः न अस्ति। अपरः अपि बालकः पुनः अन्यान् बालकान् अगणयत्, तदा अपि नव एव आसन्। अतः ते निश्चयम् अकुर्वन् यत् दशमः नद्यां मग्नः। ते दुःखिता तुष्टिम् अतिष्ठन्। तदा कश्चित् पथिकः तत्र आगच्छत्। सः तान् बालकान् दुःखितान् दृष्ट्वा अपृच्छत्, बालकाः, युष्माकं दुःखस्य कारणं किम्? बालकानां नायकः अकथयत्, वयं दश बालकाः स्नातुम् आगताः, इदानीं नव एव स्मः, एकः नद्यां मग्नः इति। पथिकः तान् अगणयत्, तत्र दश बालकाः एव आसन्। सः नायकम् आदिशत्, त्वं बालकान् गणय। सः तु नव बालकान् एव अगणयत्। तदा पथिकः अवदत्, दशमः त्वम् असि इति। तत्र श्रुत्वा प्रहिष्टाः भूत्वा सर्वे गृहम् अगच्छन्। शब्दार्थः, इदानीम् अब एकदा एकवार स्नानाय नहाने के लिए निर्मलं साफ शीतलं ठंडा तीर्त्वा तैरकर नायकः नेता चिरं देर तक उत्तीर्णाः पार कर लिया। तदा तब अगणयत् गिना, स्नात्वा नहाकर अपरः दूसरा, पुनः फिर दोबारा, आसन थे थी, नद्यां नदी में, तूष्णीं मौन पथिकः राहगीर, स्नातुं स्नान के लिए, मग्नः डूब गया, प्रहिष्टाः आनंदित प्रसन्न। श्रुत्वा सुनकर इति उद्धरण की समाप्ति का सूचक अव्यय। अभ्यासः, उच्चारणं कुरुत पुल्लिंगे स्त्रीलिंगे नपुंसकलिंगे। एकः, एका, एकम्। द्वौ, द्वे, द्वे। त्रयः, तिस्रः, त्रीणि। चत्वारः, चतस्रः, चत्वारि।